चतुर्दशे वार्षिक शिखर सम्मेलने प्रधानमंत्री नरेंद्र मोदी जापानस्य प्रधानमंत्री फुमियो किशिदा च प्रतिनिधिमण्डलस्तरीय वार्तायां भागं गृहीतवन्तौ। उभयोः देशयोः मध्ये आर्थिकान् सांस्कृतिक सम्बन्धान् च सुदृढीकर्तुं विचार विमर्शो जातः। विदेश मंत्री डॉक्टर सुब्रह्मण्यम जयशंकरः ऑस्ट्रियायाः यूरोपीयान्ताराष्ट्रीय विषयाणां संघीय मन्त्रिणा अलेक्जेंडर शालेन वर्येण सह उपवेशनं विधास्यति। केन्द्रीयः कृष्णागार खनिज संसदीय कार्यमंत्री प्रह्लाद जोशी अद्य नवदिल्ल्यां त्रिदिवसीयम् अन्ताराष्ट्रीय भूगर्भीय कांग्रेस इत्येतं सम्मेलनं प्रातिभासिकतन्त्रेण समुद्घाटयिष्यति। नागालैंडं सम्प्रति भारतस्य प्रथमा विधानसभा अस्ति, यया नेशनल ई-विधान परियोजना सफलतापूर्वकं प्रवर्तिता। रूस यूक्रेन संघर्षे 25तमे दिने यूक्रेनेन रूसीय बर्बरतां निन्दयितुं चीनं समाहूतम्। अपि च क्रीडावार्तासु भारतीयः युवक्रीडकः लक्ष्यसेनः ऑल इंग्लैंड ओपन बैडमिंटन प्रतिस्पर्धायाः एकलवर्गस्य निर्णायकचक्रं प्राविशत्। 21 वर्षानन्तरं पुरुषैकल निर्णायकद्वन्द्वे क्रीडिष्यति भारतीयः क्रीडकः लक्ष्यसेनः। अभिवादे, अहमस्मि सुरेश चंद्र शर्मा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी जापान देशीय प्रधानमंत्री फुमियो किशिदा च नैकेषु सार्थक विषयेषु चर्चां कृतवन्तौ। उभयोः देशयोः मध्ये आर्थिकान् सांस्कृतिक सम्बन्धान् च सुदृढीकर्तुमपि विचार विमर्शो जातः। चतुर्दशे वार्षिक शिखर सम्मेलने प्रधानमंत्री मोदी जापानस्य प्रधानमंत्री फुमियो किशिदा च प्रतिनिधिमण्डलस्तरीय वार्तायां भागं गृहीतवन्तौ। उभाभ्यां पारस्परिक हितानां क्षेत्रीयेषु वैश्विक प्रकरणेषु च विचार विमर्शो कृतः, येन हिंद प्रशांत क्षेत्रे शांति स्थिरता समृद्धिश्च सहभागित्वं संवर्धयेत्। भारत जापानयोः विशिष्टे रणनीतिके वैश्विक सहयोग परिदृश्ये च बहुकोणीयः सहयोग संबंधः वर्तते। सम्मेलनानन्तरं रक्षा विकास योजनायाः 6 अनुबन्धेषु हस्ताक्षराणि विहितानि। प्रधानमंत्री मोदी फुमियो किशिदा च उभयोः देशयोः मध्ये आर्थिक सहभागित्वस्य असाधारण संभावना विषये भारत जापान आर्थिक मंचं संबोधितवन्तौ। प्रधानमन्त्रिणा मोदिना भारते जापानं निवेशस्य बृहत् सहभागित्वदेशरूपेण प्रख्यापितवान्। विदेश सचिव हर्षवर्धन श्रृंगलाः वार्ताहरान् सम्बोधयन् समुदीरितवान् यत् प्रधानमन्त्रिणा नरेंद्र मोदिना अथ जापान देशीय प्रधानमन्त्रिणा किशिदा वर्येण च स्वीय दृष्टिकोण पुरस्सरं विचाराः विनिमयीकृताः। उभाभ्यां नेतृभ्यां प्रवर्तमानं संघर्षं मानवीय संकटं चाभिलक्ष्य गभीरा चिंता प्रकटिता। इंडो पैसिफिक इत्येतस्य हिंद प्रशांत क्षेत्रस्य व्यापक प्रभावस्य आकलनमपि उभाभ्यां सम्यक्तया कृतम्। Essentially, the Prime Minister has expressed their seriousness about the ongoing conflict and the humanitarian crisis in Ukraine, assessed its broader implications, particularly for the Indo-Pacific region. They emphasized that the contemporary global order had been built on the UN Charter, international law, and respect for the sovereignty and territorial integrity of states. They underscored the importance of safety and security of nuclear facilities in Ukraine. And acknowledged active efforts by the IAEA towards it. They reiterated their call for an immediate cessation of violence and noted that there was no other choice but the path of dialogue and diplomacy for the resolution of the conflict. The leaders affirmed that they would undertake appropriate steps to address the humanitarian crisis in Ukraine.
विदेश सचिवः जापान देशीय प्रधानमन्त्रिणः फुमियो किशिदा वर्यस्य एतां यात्रां प्रथम विदेश यात्रा रूपेण विज्ञापितवान्। प्रोक्तवान् च यत् यात्रा सम्बद्धाः नैकाः विषयाः प्रथमं वारं दृश्यन्ते। This is the first meeting of the two leaders since Prime Minister Kishida took office last year in October. Significantly, this has been Prime Minister Kishida's first visit outside of Japan. And if you recall at the press conference, he also said that he had made it a point that his first visit outside of Japan would be to India. This is the first for India. This is the first incoming visit of a Prime Minister at the level of head of state or government in this year, 2022. This year also marks the 70th anniversary of the establishment of diplomatic relations between India and Japan. And you're also aware that Japan is hosting the next Quad Leaders Summit in the coming months. विदेश मंत्री डॉक्टर सुब्रह्मण्यम जयशंकरः ऑस्ट्रियायाः यूरोपीयान्ताराष्ट्रिय विषयाणां संघीय मन्त्रिणा अलेक्जेण्डर् शालेनबर्गेण सह उपवेशनं विधास्यति। श्री शालेनबर्गः भारतस्य त्रिदिवसीय यात्रायै आधिकारिक यात्रायै अत्र सम्प्राप्तः वर्तते। केन्द्रीय कृष्णांगार खनि संसदीय कार्यमंत्री प्रह्लाद जोशी अद्य नवदिल्ल्यां त्रिदिवसीयम् अन्ताराष्ट्रिय भूगर्भीय कांग्रेस इत्येतं सम्मेलनं प्रातिभासिकतन्त्रेण समुद्घाटयिष्यति। नागालैण्डं सम्प्रति भारतस्य प्रथमा विधानसभा संवृत्ता, यया नेशनल ई-विधान परियोजना सफलतापूर्वकं प्रवर्तिता। एतदर्थं नागालैण्ड विधानसभा सचिवालयेन सर्वाः व्यवस्थाः प्रकल्पिताः सन्ति। संयुक्त राष्ट्र मानवाधिकार कार्यालयेन संसूचितं यत् यूक्रेने विगत दिवसं यावत् न्यूनातिन्यूनं 850 जनाः मृत्युमुपगताः, अथ सहस्राधिकाः जनाश्च व्रणिताः। संयुक्त राष्ट्र मानवाधिकार कार्यालयेन विज्ञापितं यत् अधिकांशतः जनाः प्रक्षेप्यास्त्रैः वायवीय आक्रमणैश्च हताः। एतन्मध्ये संयुक्त राष्ट्र शरणार्थी अभिकरणेन विज्ञापितं यत् 33 लक्षाधिकाः शरणार्थिनः रूस देशीय सैन्याभियानं परं यूक्रेनतः विस्थापिताः, अथ प्रायशः 65 लक्षाधिकाः यूक्रेन मध्ये एव विस्थापिताः अभूवन्। केन्द्रीय गृहमंत्री अमित शाह स्वीय द्विदिवसीय यात्रान्तर्गतं जम्मू कश्मीरे नैकेषु कार्यक्रमेषु भागं गृहीतवान्। श्री शाह उपराज्यपालेन मनोज सिन्हा वर्येण अथ केन्द्रशासित प्रदेशस्य जम्मू कश्मीरस्य वरिष्ठाधिकारिभिः समं जम्मू कश्मीरे सुरक्षा स्थितेः समीक्षां कृतवान्। गृहमंत्री सुरक्षा स्थितौ परिष्कारस्य प्रशंसामपि विहितवान्। श्री शाह आतंकिनः विरुध्य सक्रियाभियानाय बलं दत्तवान्। सममेव श्री शाह जम्मू कश्मीरे मादक द्रव्य नियंत्रण प्राधिकरणस्य सुदृढीकरणायपि आदिष्टवान्। गृहमंत्री समृद्ध शांतिपूर्णस्य जम्मू कश्मीरस्य प्रधानमन्त्रिणः संकल्पनां सुदृढीकर्तुमपि अनुरोधं कृतवान्। कश्मीर के अंदर पाक प्रेरित आतंकवादियों का सामना करना हो, चाहे उत्तर पूर्व के अंदर अशांति फैलाने वाले ग्रुपों को समाप्त कर शांति को बहाल करना हो, ये तीनों क्षेत्र में सीआरपीएफ ने बहुत सराहनीय भूमिका निभाई है। और मैं विश्वास के साथ कह सकता हूं, जिस प्रकार से मोदी जी के प्रधानमंत्री बनने के बाद कश्मीर माओवादी क्षेत्र और उत्तर पूर्व में जिस दृढ़ता के साथ सीआरपीएफ ने काम शुरू किया है, मुझे विश्वास है कि कुछ ही सालों के अंदर ये तीनों क्षेत्र के अंदर शायद सीआरपीएफ को बहाल करने की जरूरत ही न हो। चिर शांति का एक साम्राज्य तीनों क्षेत्र में हम बना पाएंगे। देहरादूने मुख्यमंत्री विषये निर्णयग्रहणाय उत्तराखण्ड विधायक दलस्य उपवेशनम् अद्य
पंजाबे गतदिने आम आदमी पार्टी इति शासनस्य 10 मन्त्रिणः संवैधानिकवचनोक्तिं स्वीकृतवन्तः। तत्र हरपाल सिंह चीमाः प्रमुखः, यः इतः पूर्वमपि विधायकरूपेण चितः आसीत्। तत्रैव लखनऊ नगरस्य अटल बिहारी वाजपेयी प्राङ्गणे मासस्यास्य 25 दिनाङ्के सायं 4 वादने योगी आदित्यनाथ शासनस्य विरचन समारोहः समायोज्यते। सममेव गोवायां मणिपुरे चापि शासन विरचन सम्बद्ध कार्यान्वयनं तीव्रीभूतम्। राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 19,80,कोट्युत्तर एकाब्जमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् गतदिने देशे 63,13,00,000 जनाः कोरोना सूच्यौषधानि स्वीकृतवन्तः। साम्प्रतं यावत् 12तः 14 वर्षीय वयोवर्गीये 6,70,000,16,00,000 बालाः सूच्यौषधानि स्वीकृतवन्तः। यूक्रेनस्य राष्ट्रपतिः व्लादिमीर् ज़ेलेन्स्की रूसेन सह व्यापकशान्तिसंवादाय समाह्वानं कृतवान्। स्वीये दृश्यसञ्चारतन्त्रीये सन्देशे ज़ेलेन्स्की प्रोक्तवान् यत् यूक्रेनस्य क्षेत्रीयाम् अखण्डतां न्यायं च प्रवर्तयितुं शान्त्युपवेशनाय सम्यक्तया सम्प्रति समयः उचितः। यदि एतत् न जातं तर्हि रूसस्य एतादृशा हानिः भविष्यति यस्य प्रभावेण भविष्ये अपूर्णया क्षतिः दरीदृश्येत्। असौ रूसकुलीनवर्गेषु नियन्त्रणाय स्विट्जरलैण्डः प्रार्थितः। न्यूजीलैण्डे अनुवर्तमानायाम् ICC महिला विश्वचषकीय क्रिकेट् स्पर्धा शृङ्खलायाम् ऑस्ट्रेलिया दलेन भारतं 6 क्रीडकैः पराजितं। प्रथमं दण्डेन क्रीडता भारतेन ऑस्ट्रेलियायाः पुरतः 78,200 धावनाङ्कानां विजयलक्ष्यं स्थापितम् आसीत्। भारतीयः युवक्रीडकः लक्ष्यसेनः ऑल इंग्लैंड ओपन बैडमिंटन प्रतिस्पर्धाया एकलवर्गस्य निर्णायकचक्रं प्राविशत्। लक्ष्यसेनः उपनिर्णायके द्वन्द्वे मलेशिया देशीयं ली ज़िजिया इत्येनं क्रीडकं 21-13, 12-21 अथ 21-29 इत्यन्तरालेन पराजितवान्। यद्यपि स्पर्धाया प्रथमे चक्रे मलेशिया देशीयः क्रीडकः पराजितः, परं द्वितीये चक्रे तेन लक्ष्यसेनः पराजितः। ततः उत्कृष्ट प्रदर्शन पुरस्सरं लक्ष्यसेनः तृतीयं चक्रं विजित्य प्रतिस्पर्धायाः निर्णायकं चक्रं प्राविशत्। अद्य विश्वचटका दिवसः अस्ति। एषः दिवसः प्रतिवर्षं मार्च मासस्य 20 दिनाङ्के आयोज्यते। चटकाः प्रति जागरूकतावर्धनाय 10-2000तमे वर्षे एषः दिवसः इदं प्रथमतया आमानितः। ध्यानास्पदम् अस्ति यत् सम्प्रति चटकानां संख्या न्यूनतरा जाता अस्ति। एतस्मिन् दिवसे चटकानां संरक्षकाः पुरस्कारैः सम्मानिताः भवन्ति। प्रियाः दर्शकाः, वार्तावली कार्यक्रमस्य सद्यस्तनं संस्करणम् अद्य प्रातः 7:30 पुनः प्रसार्यते। अस्मिन् अङ्के युवकवित्र्या श्रुति कानिटकर वर्या सह विशेषसंवादः, जयपुरे समायोजितस्य आयुष्यमहोत्सवस्य वृत्तान्तविशेषः च अस्ति। प्रमादेन क्षयो भवेत् सहासमसृणाननां सरसरासराज्ञीं रसैर् अनक्ति परमस्तदालसति दिव्यरङ्गोत्सवः। प्रस्तुतवन्तः नवीनान् औषधप्रयोगपदार्थान् आयुर्वेदमेलके एतस्मिन्। जनगण शुभङ्करी, आनन्दकरी, बन्धुभावोल्लासकरी, स्नेहभाजनकरी च। सीने में जलन, आँखों में तूफान सा क्यों है? इस शहर में हर शख्स परेशान सा क्यों है? एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।